इञ् भवति। तर्हि प्रथमम् उदाहरणम् औदुम्बरिः इति। औदुम्बरिः इति उदाहरणम्। औदुम्बरिः उदुम्बर इति प्रदेशस्य नाम। साल्वावयवः उदुम्बर इति शब्दः। तत्र उदुम्बरस्य उदुम्बर इति इदानीं वदन्ति गुरुदास्पुर् इति, तस्य पार्श्वे कुत्रचित् अस्ति उदुम्बर शब्दः। उदुम्बर, तिलखला, भद्रकरा, पुनः किं किम् आसीत् भूलिङ्ग शरदण्ड इति प्रदेशः। उदुम्बराणां राजा अपत्यं वा इत्यर्थे उदुम्बराणां राजा अपत्यं वा इत्यर्थे उदुम्बर शब्दात् किं भवति इञ् प्रत्ययः। उदुम्बर इञ्, उदुम्बर इञ्, ञकारस्य लोपः आदिवृद्धि औदुम्बर इ यस्यति च इति अकारलोपः औदुम्बर इ औदुम्बरि सुप्रत्ययरुत्वे विसर्गे औदुम्बरिः इति रूपं भवति। औदुम्बरिः। प्रात्यग्रथिः इति अपर शब्दः। विवरणं तु मया पूर्वं कृतम्। इदानीं प्रात्यग्रथानां राजा अपत्यं वा इत्यर्थे प्रत्यग्रथानां राजा अथवा अपत्यम् इत्यर्थे प्रत्यग्रथ शब्दः, प्रत्यग्रथ शब्दात् इञ् प्रत्ययः। प्रत्यग्रथ इ आदिवृद्धि प्रात्यग्रथ इ यस्यति च इति अकारलोपः प्रात्यग्रथ इ प्रात्यग्रथि सुप्रत्ययरुत्वे विसर्गे प्रात्यग्रथिः। कालकूटिः इति अपरः शब्दः। कलकूटानां राजा अथवा अपत्यम् इत्यर्थे कलकूट शब्दः। कलकूट शब्दात् अनेन सूत्रेण इञ् प्रत्ययः। कलकूट इ आदिवृद्धि कालकूट इ यस्यति च इति अकारलोपः कालकूट इ कालकूटि सुप्रत्ययरुत्वे विसर्गे कालकूटिः। आश्मकिः इति अश्मक अश्मकानां राजा अपत्यं वा इति विग्रहम्। अश्मकानां राजा अपत्यं वा आश्मक आदिवृद्धि यस्यति च इति अकारलोपः आश्मक इ आश्मकि प्रातिपदिके सुप्रत्ययरुत्वे विसर्गे आश्मकिः। राजनि अपि एवम् इति उक्तम्। राजनि अपि एवम् अर्थात् क्षत्रियार्थेपि एवं भवति। अग्रिमं सूत्रम्, एतत् सूत्रमपि वयं पूर्वं पठितवन्तः श्रुतवन्तः। ते तद्राजाः इति। ते तद्राजाः इति तत्र तद्राजसंज्ञाविधायकं सूत्रमेतत्। तद्राज इति एक संज्ञाविधायकं सूत्रमस्ति। ते तद्राजाः इति। तद्राजाः जनपदशब्दात् क्षत्रियात् प्रत्ययः इत्यादि अनुवर्तते। तर्हि अनादि प्रत्ययानां जनपद शब्दात् क्षत्रियात् विहितानाम् अनादि प्रत्ययानाम् अनादयः विहिताः अनादयः किं भवति एतत् संज्ञाः स्युः। एतत् संज्ञाः स्युः इत्युक्ते तद्राजसंज्ञाः स्युः। अनादीनां तत्र किं भवति तत्र किं भवति पश्यतु एकवारं पश्यामः। अत्र पश्यतु ते इत्यनेन ते तद्राजाः इति अस्ति खलु सूत्रे। ते इत्यनेन किम् उद्दिश्यते? ते इत्यनेन जनपदाद् इत्यारभ्य विहिताः अनादयः परामर्श्यन्ते इति।
जनपदाजाजकात् क्षत्रियादान्येति पूर्वं वयं पठितवन्तः। ततः आरभ्य ये प्रत्ययाः विहिताः ते तद् जनपदक्षत्रियादन्येति 41166 इति सूत्रम्। ततः आरभ्य ये प्रत्ययाः विहिताः सन्ति ते कस्मिन् अर्थे जनपदशब्दादित्यारभ्य विहिताः अञादयः परामर्श्यन्ते। तेषां का संज्ञा? तद्राजसंज्ञा भवति। तत्र एक विशिष्टसंज्ञा दत्ता, तद्राजसंज्ञा इति। अग्रे कार्यलाभाय तस्य प्रयोजनं भवति, कार्यार्थं प्रयोजनम्। एतद्राजाः सूत्रार्थः स्पष्टः, संज्ञासूत्रमस्ति, विवरणं तु अग्रे भवति। तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति सूत्रम्। एतद् वस्तुतः अस्मिन् प्रकरणे नास्ति, द्वितीय अध्यायस्य चतुर्थपादे अस्ति सूत्रं। तत्र 62तमं सूत्रमेतत् सन्दर्भानुसारम् अत्र स्वीकृतमस्ति। तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति सूत्रम्। तद्राजस्य बहुषु तेनैव अस्त्रियाम् इति। तद्राजस्य बहुषु तेन एव अस्त्रियाम् इति लुक् इति अनुवर्तते। नक्षत्रियार्ष इति सूत्रात् लुक् इति अनुवर्तते। नक्षत्रियार्षनितो यूनि लुगणियोः इति सूत्रम्। नक्षत्रियार्षनितो यूनि लुगणियोः इति सूत्रात् लुक् इति अनुवर्तते। बहुषु इत्यस्य अन्वयः तद्राजस्य इत्यनेन भवति। तेनैव सूत्रार्थः भवति, पश्यामः। बहुषु अर्थेषु तद्राजस्य लुक् स्यात् तदर्थकृतबहुत्वे इति, न तु स्त्रियाम्। एतद् वयं पूर्वमपि एतत् सूत्रं वयम् एकवारं द्विवारं वा उल्लेखं कृतवन्तः। तदा अग्रे पठामः इति आसीत्। तद्राजस्य बहुषु तेनैव स्त्रियाम्। सूत्रार्थः यत्र बहुवचनविवरणं भवति, बहुवचनं भवति, बहुषु अर्थेषु तद्राजस्य लुक् स्यात्। तद्राजसंज्ञकस्य प्रत्ययस्य किं भवति? लुक् लोपः स्यात्। कुत्र? बहुषु, कुत्र? तदर्थकृते बहुत्वे, अर्थात् यत्र तद्राजसंज्ञकप्रत्ययाः यत्र भवन्ति तेषां बहुत्वे। तद्राजसंज्ञकशब्दाः, तद्राजसंज्ञकप्रत्ययाः येषां तद्राजसंज्ञकप्रत्ययान्तानां शब्दानां बहुवचनविवक्षायाम्, अन्येषां न। तद्राजसंज्ञकप्रत्ययान्तानां शब्दानां तदर्थकृते बहुत्वे, तदर्थकृतबहुत्वे, तदर्थकृते तस्मिन्नेव अर्थे बहुवचनविवक्षायां। यदा वयं तद्राजसंज्ञक प्रथम तस्य बहुवचनविवक्षायां किं भवति? तत्र तद्राजस्य लुक् लोपः स्यात्। न तु स्त्रियाम्, न तु स्त्रियाम् इति उक्तं। न तु स्त्रियाम् इति स्त्रीलिङ्गशब्दान् विहाय, स्त्रीलिङ्गशब्दान् विहाय इत्यर्थः। अर्थात् स्त्रीलिङ्गव्यतिरिक्त अन्यलिङ्गेषु बहुत्वविवक्षायां तद्राजप्रत्ययस्य लुक् लोपः भवति। कथं? कदा? यत्र तद्बहुत्वं तद्राजप्रत्ययस्य अर्थस्य एव भवति तत्र, अर्थात् अन्यस्य न भवति। यत्र तद्राजसंज्ञकप्रत्ययः यत्र भवति तत्रैव भवति, तस्य बहुवचनम्। उदाहरणम् इक्ष्वाकवः इति। पश्यतु, इक्ष्वाकूनां
इक्ष्वाकूणां राजा अथवा अपत्यानि, इक्ष्वाकूणां राजानः, वचनविवक्षा, इक्ष्वाकूणां राजानः अपत्यानि इत्यर्थे इक्ष्वाकु इति शब्दः, तस्मात् अन्यप्रत्ययः भवति। तर्हि पूर्वमागतमस्ति, इक्ष्वाकु शब्दः पूर्वमागतः। तर्हि तत्र किं भवति? इक्ष्वाकु शब्दः तत्र ऐक्ष्वाकु इति भवति, ऐक्ष्वाकु इति भवति प्रथमा एकवचने। तत्र किं भवति? तस्य ऐक्ष्वाकु इति प्रातिपदिकं भवति। तत्र ऐक्ष्वाकु शब्दात् बहुत्वविवक्षायां जस् प्रत्ययः भवति। ऐक्ष्वाकु इति शब्दः अन्यप्रत्ययान्तः शब्दः ऐक्ष्वाकु। इक्ष्वाकु शब्दः पठितः अस्माभिः, तेन अहं तस्य विवरणम् इदानीं न करोमि। ऐक्ष्वाकु इति शब्दः भवति, तस्मात् जस् प्रत्ययः भवति। तद्राजसंज्ञा अस्ति तस्य, तद्राजसंज्ञा अस्ति इति कृत्वा लुक् लोपः भवति अन्येन सूत्रेण। सो निमित्ताभाये नैमित्तिकस्य अपि अभायः। यदा अन्यप्रत्ययस्य लोपः यदि भवति तर्हि किं भवति? तत्सम्बन्धी अन्य आदिवृद्धि इत्यादिकमपि गच्छति। तर्हि इक्ष्वाकु जस्, इक्ष्वाकवः इति रूपं भवति। गुणः भवति जसि च, अवादेशः भवति ऋत्विसर्गे इक्ष्वाकवः इति रूपं भवति। एवमेव पञ्चालः इति, पञ्चालानां राजानः अपत्यानि वा, अत्र अन्यप्रत्ययस्य लोपः भवति। एवमेव अङ्गाः वङ्गाः इत्यादि सर्वम् अस्माभिः स्वीकर्तुं शक्यते। ते सर्वे अस्मिन् प्रकरणे तद्राजसंज्ञकाः प्रत्ययाः। तेन जनपदवाचकात् क्षत्रियादिति यत्र यत्र आगतमस्ति सर्वप्रत्ययाः तद्राजसंज्ञकाः। तत्र सर्वत्र तेषां बहुवचने एवं भवति, लुक् लोपः भवति इति आशयः। स्पष्टमभवत्? तत्र स्पष्टता, तत्र सर्वत्र बहुवचनं भिन्नं भवति। ऐक्ष्वाकुः इति तत्र भिन्नं भवति। ऐक्ष्वाकुः, ऐक्ष्वाकुः, ऐक्ष्वाकवः, इक्ष्वाकवः इत्यादि। तर्हि प्रश्नः, कथं तर्हि कौरव्याः इति बहुवचनं? कथं तर्हि कौरव्याः पशवः? पुनः तस्यामेव रघोः पाण्ड्याः इति च तत्र कौरव्यशब्दः बहुवचने, कौरव्याः इति, कौरव्याः, कौरव्यौ, तत्र कौरव्याः इति बहुवचनं कथं? तत्रापि कौरव्य इति शब्दस्य किमस्ति? तत्रापि किं भवति? कौरव्य इति तत्र बहुवचन, तत्रापि तद्राजसंज्ञकप्रत्ययः अस्ति खलु। तर्हि कुरवः इति भवितव्यं खलु। कथं कौरव्याः इति प्रयोगः? तत्रापि तद्राजसंज्ञकप्रत्ययस्य लुक् लोपः भवेत्, किमर्थं नास्ति इति प्रश्नः। तर्हि पूर्वं यदा उक्तं खलु जनपदशब्दात् विहिताद अञः लुक् अस्ति इति सर्वम् उक्तं। तर्हि कथं भवति इति कौरव्याः इत्यत्र चेत् तत्र पश्यतु मनोरमायां, पञ्चालाः जनपदशब्दात् इति यदि विहितस्य अञः लुकि आदिवृद्धिनिवृत्तिः इत्यादि अङ्गाः वङ्गाः इति बोध्यं कथं तर्हि इति कौरव्या इत्यत्र ण्यप्रत्ययस्य पाण्ड्य इत्यत्र ड्यन् प्रत्ययस्य च तद्राजतया बहुषु लुक् प्रसङ्गात् इति प्रश्नः। तत्रापि किमस्ति? कौरव्यशब्दात् ण्यप्रत्ययान्तः शब्दः तद्राजसंज्ञकः, पाण्ड्यशब्दः ड्यन् प्रत्ययान्तः तद्राजसंज्ञकः। तर्हि तत्रापि बहुषु लुक् स्यात् खलु। बहुत्वविवक्षायां
लुक् आवश्यकं खलु, तर्हि तत्र लुक् नास्ति, लुक् लोपः नास्ति, तर्हि कथम् एतस्य साधुता समन्वयः कथं करणीयः इति प्रश्नः। तदेव कथं तर्हि कौरव्याः पाण्ड्याः इति तत्र उक्तं, कौरव्ये पाण्ड्ये च साधव इति समाधेयम् इति। कौरव्ये पाण्ड्ये च साधव्य समाधेयं साधवः इति। तत्र साधुः इति सूत्रमस्ति। तत्र साधुः, तत्र साधुः इत्यर्थे यत् प्रत्ययः भवति। अस्मिन् प्रकरणे स्यात् तत्र साधुः। एकवारं पश्यतु अस्ति वा इति। तत्र साधुः इति सूत्रम्। सूत्र संख्या 4498 4498 सूत्र संख्या अस्मिन्नेव प्रकरणे वर्तते प्राग्द्वितीय अस्मिन्नेव प्रकरणे प्राग्द्वितीय अग्रिमे प्रकरणे प्रकरणे 1650 इति सूत्र संख्या दृश्यते। 560 तत्र साधुः इति। अग्रे साधुः अग्र्यः, सामसु साधुः सामान्यः इति। सप्तमी समर्थान्त प्रातिपदिकात् कुशलः वा प्रवीणः वा इत्यर्थे यत् प्रत्ययः भवति। कुशलार्थे वा प्रवीणः इत्यर्थे किं भवति? यत् प्रत्ययः भवति। तत्र साधुः इति। तर्हि तस्य तु तद्राजसंज्ञा नास्ति। तस्य यत् प्रत्ययस्य किं नास्ति? तत्र एतत् नास्ति इत्युक्ते तद्राजसंज्ञा नास्ति। कारण तत्र साधुः इति भिन्नस्थाने अस्ति। तद्राजसंज्ञा कुत्र अस्ति? केवलं जनपदशब्दात् क्षत्रियात् इत्यत्रैव तद्राजसंज्ञा अस्ति। तत्र साधुः इत्यत्र तत्र किं नास्ति? तद्राजसंज्ञा नास्ति। कारण तद् भिन्नभागः, भिन्नप्रकरणं। तद्राजशब्दः लिमिटेड् अस्ति। अर्थात् तत्र उक्तं पूर्वमेव, जनपदशब्दात् क्षत्रियात् अन्येति सूत्रात् आरभ्य कानिचन सूत्रेषु ये प्रत्ययाः विहिताः जनपदशब्दात् तत्रैव केवलम् अन्यप्रत्यय तद्राजसंज्ञा अस्ति। तस्मात् बहिः तद्राजसंज्ञा नास्ति। तत्र साधुः इति सूत्रं तद्राजसंज्ञा अन्तर्गतं नास्ति। तेन कारणेन अत्र तद्राजसंज्ञा नास्ति। तद्राजसंज्ञा नास्ति इति कृत्वा अत्र लुक् नास्ति, लुक् लोपः न भवति। तदेव उक्तं तत्र कौरव्ये पाण्ड्ये च साधव इति समाधेयम्। साधव इति समाधेयम् इत्युक्ते कुशलाः इत्यर्थः। तत्र साधु इति यत् प्रत्ययः भवति, तत्र यत् प्रत्ययान्तः शब्दः। तेन कारणेन तत्र कौरव्य इति रूपं भवति। अनन्तरं पुनः किं भवति? पाण्ड्य इति रूपद्वयं तत्र भवति इति। तद्राजसंज्ञा नास्ति इति कृत्वा तत्र न भवति इति उक्तं। तेन तत्र विषयः समाप्तः। अग्रे गच्छामः। पुनः प्रश्नः, तर्हि तत्र किमस्ति? तत्र वस्तुतः भवितव्यं, परन्तु नास्ति। तत्र लुक् लोपः नास्ति इति। अपरन्तु किं भवति? रघूणाम् अन्वयं वक्ष्ये इति रघुवंशे कालिदासः रघूणाम् अन्वयं वक्ष्ये इति अस्ति। पुनः निरुध्यमाना यदुभिः कथंचित् इत्यपि अस्ति। इति रघुशब्दः यदुशब्दः इति शब्दद्वयम्। तत्र किमस्ति? रघूणाम् अन्वयं वक्ष्ये इत्यत्र पुनः यदुभिः इति तत्र वस्तुतः राघवाणाम् इति करणीयं भवति।
तत्र तु लुक्लोपस्य कोऽपि संभावना एव नास्ति। रघु इति शब्दः, रघोः अपत्यं राघवः, रघोः अपत्यं राघवः। तर्हि राघवस्य बहुवचनं किं स्यात्? राघवाणाम् इति स्यात् खलु। राघवः, राघवौ, राघवाणाम् इति तत्र अस्ति। अयं शब्दः राघवः इति शब्दः अपि कुत्र नास्ति? लुक् मध्ये नास्ति, लुक् लोपान्तर्गतं नास्ति, अर्थात् तद्राजसंज्ञा नास्ति। तद्राजसंज्ञा नास्ति चेत् कथं लुक् लोपः जातः? तत्र पश्यतु, रघूणाम् इति राघवः, राघवौ, राघवाणाम् इति भवितव्यम्। तस्मिन् स्थाने किम् अस्ति? कालिदासः किं लिखति? रघूणाम् इति लिखति। एवमेवं यदुभिः इति बहुवचने, यदुभिः वस्तुतः यादवः, यादवः, यादवौ, यादवाः इति करणीयम्। तर्हि बहुवचने यादवैः इति करणीयम्, परन्तु यदुभिः इति दृश्यते, तत्रापि लुक् लोपः, तद्राजसंज्ञा तु नास्ति एव। तर्हि कथं लुक् लोपः अत्र? यदि यदि तद्राजसंज्ञा अस्ति, तद्राजसंज्ञा अस्ति चेत् योग्यं, परन्तु अत्र तद्राजसंज्ञा नास्ति। तद्राजसंज्ञा नास्ति चेदपि तत्र किं भवति? लुक् लोपः दृश्यते। तत्र किं भवति? अतिव्याप्तिदोषः भवति। अर्थात् यत्र लक्षणमस्ति तत्र भवति, लक्षणव्यतिरिक्तस्थानेषु अपि भवति चेत् अतिव्याप्तिः अस्ति। तर्हि अतिव्याप्ति कथम् एवम् इति प्रश्नः। रघूणाम् अन्वयं वक्ष्ये निरुध्यमाना यदुभिः कथञ्चित् इति उभयत्रापि लुक् लोपः दृश्यते, परन्तु लुक् लोपस्य निमित्तं तु नास्ति, निमित्तं नास्ति। निमित्ताभावे पुनः कार्यप्रवृत्ति नैमित्तिकं, निमित्तं नास्ति पुनः नैमित्तिकं तु अस्ति, तत्तु न भवति, तत्र दोषः। तस्मिन् विषये वदति रघु यदु शब्दयोः तदपत्ये लक्षणया इति। वस्तुतः रघुशब्दः वा यदुशब्दः तत्र जनपदवाची नास्ति। तेन कारणेन तद्राजसंज्ञा तु भवितुमेव नार्हति। तथापि तत्र एवं प्रयोगः दृश्यते। तर्हि तत्र यादवैः इति करणीयं, तस्मिन् स्थाने यदुभिः इति दृश्यते। तर्हि तस्य उक्तं समाधानं रघु यदु शब्देभ्यः अपत्यार्थे लक्षणया अस्ति। वस्तुतः एतत् शब्दद्वयमपि किं नास्ति? अपत्यप्रत्ययान्तशब्दः नास्ति इति। तदपत्ये लक्षणया इति, लक्षणावाची अस्ति इति उक्तं। प्रयोग लक्षणया प्रयोगः इति। तत्र किमपि तथा उक्त्वा आचार्यः विषयं तत्र समापयति। पश्यतु, तत्र ततश्च न इदम् अपत्यप्रत्ययान्तम् इति भावः। अर्थात् एतौ शब्दौ अपत्यप्रत्ययान्तौ न, लक्षणाबीजं तु रघु यदु समानवृत्तिकत्वं बोध्यम् इति। तत्र रघुशब्दः अनन्तरं यदुशब्दः च समानतया तत्र प्रयुक्तः इति कृत्वा तस्य तत्र अपत्यार्थप्रयोगः नास्ति, अपत्यप्रत्ययान्तं नास्ति इति स्वीकरणीयम् इति आचार्यस्य मतं। तेन तत्र एवं तावत्पर्यन्तम् अत्र अस्ति। इदानीं वयम् अत्र तिष्ठामः।